नमो नमः। अहम् एकां कथां वदामि। एकः बालकः अस्ति। सः ज्वरपीडितः अस्ति। माता आगच्छति, औषधं ददाति। बालकः औषधं न स्वीकरोति। बालकः वदति, औषधं कटु अस्ति। माता चिन्तयति, एकम् उपायं करोति। माता आपणं गच्छति, रसगोलकम् आनयति। औषधं रसगोलके स्थापयति। माता रसगोलकं ददाति। बालकः रसगोलकं स्वीकरोति। माता गच्छति। केनचित् कालेन माता आगच्छति। माता बालकं पृच्छति, भोः बालक, रसगोलकं कथम् अस्ति? बालकः वदति, रसगोलकं मधुरम् अस्ति, किन्तु तस्य बीजं कटु अस्ति। अतः अहं रसगोलकं खादामि, बीजं क्षिपामि।